पदीने दशकम् उत्तानपादनृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्निधरामभीष्टा अन्या सुनीतिरिदि भर्दुरणा सा त्वामेव नित्यमकतिस् शरणं गदाबूत् अङ्गेऽपि दुःसुरुचिपुत्रकम् उत्तमं तं दृष्ट्वा द्रिव अचिक्षिबे किल शिशुस् सुतरां दुःसन्त्यजा खलु भवद्विमुखैरसूया त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं दुरुक्तिनिहतः सगदो निजाम्बां साभिस्वकर्मगदिसन्तरणाय पुंसां तद्बादमेव शरणं शिशवे शशंस आकर्ण्यसोऽपि भवदर्शननिश्चितात्मा माणीनिरेत्य नगरात् किल पञ्चवर्षः न्दृष्ट नारदनिवेदितमन्त्रमार्गस् त्वामाररादतपसा मनु मधुगाननान्ते ताते विशन्न हृदये हरीं गतेन क्षीनारदेन परिसान् तितचित्तवृत्तौ बालस्तदर्पितमनास्क्रमवर्धितेन निन्ये कठोरतपसा किल पञ्चमास तावत्तवो बलनिरिच्छसितेऽधिकन्ते देवातितस्त्वमुदयत् करुणाद्रचिताः त्वद्रूपचित्रसनिलीनमते पुरस्ताद् आविर्बभुविधविभो गरुडाधिरूढः त्वद्दर्शनप्रमदभारतरङ्गिदं तं दृक्ं निमग्नमिव रूपरसायने ते तुष्टुशमानमवगम्य कपोलदेशे संस्पृष्टवानसि धरेण तावद्विबोध विमलं प्रणुवन्तमेनम् आपाशतास्त्वमवगम्य तदीयभावं राज्यं चिरं समनुभूय भजस्व भूयस् सर्वोत्तरं ध्रुवपदं विनिवृत्तिहीनम् इत्युच्युषि त्वयि गदे नृपनन्दनोऽसौ आनन्दिता किल जनो नगरीमुपेतः रेमे चिरं भवदि अनुग्रहपूर्णकामस्ताते गदे च वनमादृतराज्यभारः यक्षेन देवनिहते पुनरुत्तमेऽस्मिन् यक्षै सयुद्धनिरतो विरतो मनुक्त्या शान्त्या पेदात् पे त्वद्भक्तिमेव सुदृढा मवृणोन् महात्मा अन्ते भवत्पुरुषनीतविमानयातो मात्रा समं ध्रुवपदे मुतितो यमास्ते एवं स्वभृत्यजनपालनलोलतिस्त्वं वादालयादिव निरन्तिममामयौ